जय जिनेन्द्र। स्नातस्याथोय स्नातस्य प्रतिमस्य मेरुशिखरे शच्या विभो शैशवे रूपालोकनविस्मयामृतरस भ्रान्त्या भ्रमचक्षुषा उन्मृष्टं नयनप्रभाधवलितं क्षीरोदकाशङ्कया वक्त्रं यस्य पुनः पुनः सजेति श्रीवर्धमानो जिनः हंसा साहत पद्मरेणुकपिश श्रीनार्मं वां बहुभूते कुम्भैरप्सरसां पयोधरभर प्रस्पर्धिभिः काञ्चनैः येषां मन्दररत्नशैलशिखरे जन्माभिषेकः कृतः सर्वैः सर्वसुरासुरेश्वरगणैस्तेषां नतोऽहं क्रमान् अर्हद्वक्त्रप्रसूतं गणधररसितं द्वादशाङ्कं विशालं चित्रं भव्यर्थयुक्तं मुनिगणवृषभैर्धारितं बुद्धिमभिमोक्षाय द्वारभूतं व्रतचरणफलं ज्ञेयभावप्रदीपं भक्त्या नित्यं प्रपद्ये श्रुतमहमखिलं सर्वलोकैकसारम् निष्पं कव्योमनीलद्युतिमलसदृशं बालचन्द्राभदृष्टं मत्तं घण्टारवेन प्रसुदमदजलं पूरयन्तं समन्तात् आरूढो दिव्यनागं विचरति गगने कामदः कामरूपी यक्षः सर्वानुभूतिर्दिशतु मम सदा सर्वकारेषु सिद्धिम्।